श्री गणपति अथर्वशीर्ष पाठ का महत्व क्या है। जो व्यक्ति गणेश जी के इस कवच का प्रतिदिन नित्य पाठ करता है उसको समस्त सिद्धियां प्राप्त हो जाती है। साधक के सभी विघ्नों का नाश हो जाता है, उसके समस्त पाप कट जाते हैं। शत्रु पीड़ा, ग्रह पीड़ा और जटिल लोगों से ये कवच रक्षा करता है। इस कवच के पढ़ने से घर में अपार धन धान्य की वृद्धि होती है। साधक की सर्व मनोकामना पूर्ण हो जाती है। इसलिए प्रत्येक गणेश जी के भक्त को अथर्वशीर्ष का पाठ करना चाहिए। अब आरंभ करते हैं अथर्वशीर्ष का पाठ। 21 आवर्तन है और इसे रामबा के श्री गणपति मंदिर में किया गया। श्रीरंगे सुष्टु वांसतनु नुर्विवेक्षेम देवतमदायु। ओम स्वस्ति नींद्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्तिर्न साक्षो अरिष्टनेमि स्वस्तिर्नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरि ओम। नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात्। तं वाङ्मयस्तं चिन्मया तमानन्दमयस्तं ब्रह्ममया त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेशति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः चत्वारि वाक्पदानि त्रयातीता तं देवत्रयातीता तं कालत्रयातीता तं मूलाधारतितोऽसि नित्यं त्रयात्मका स्वामी योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इंद्रस्तं अग्निस्तं वायुसूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो। उच्चार्य वर्णादीन्तनन्तरम् अनुस्वारो परोत्तरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारो पुररूपं ककारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं गणेश विद्या गणकऋषि निसृद्गायत्री छंदा गणपति देवता। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। दन्तं चतुरस्रं पाशमकुशधारणं रथं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतं तं च सृष्ट्यादौ प्रकृते पुरुषात् परम्। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरि ओम। नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं। अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिष्यम्
पश्चात्तात् पुरस्तात् उत्तरात्तात् दक्षिणात्तात् चोद्वार्तात् अधरात्तात् सर्वतो मां पायि पायि समन्तात् तम वाङ्मय तम जिन्मय तमानंदमय तम ब्रह्ममय तम सच्चिदानंदादित्योऽसि तम प्रत्यक्षं ब्रह्मासि तम ज्ञानमयो विज्ञानमयसि इदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारो परोतरा अर्धेन्द्विलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पुरोरूपम् अकारो मध्यरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सैषा गणेशविद्या निश्रुत गायत्री छंदा गणपति देवता ओम गंगणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमंकुशधारणं रदं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनामुरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओं नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं घृतं वच्मि सत्यं वच्मि अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोषिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवाधरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं चिन्मय तमानन्दमयस्तं ब्रह्ममय तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारो परोतरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पुरोरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषि निश्रुत गायत्री छंदा गणपति देवता ओम गंगणपते नमः एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमंकुशधारणं रदं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं
भक्तानुकंपिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलंबोदराय एकदंताय विघ्ननाशिनि शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तार अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मय तमानन्दमयस्तं ब्रह्ममय तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो गणादीं पुरमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारो परतरा अर्धेन्दुलितं तारेण रुद्धं एतत्तमनुस्वरूपं गकारो पुररूपम् अकारो मध्यरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता संधि सैषा गणेश विद्या गणकऋषि निश्रुतगायत्री छंदा गणपति देवता ओम गं गणपते नमः एकदंता विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमंकुशधारणं रदं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकंपिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् एवं ध्यायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलंबोदराय एकदंताय विघ्ननाशिनि शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं चिन्मय तमानन्दमयस्तं ब्रह्ममय तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो
गणादीं पुरमुच्चार्य वर्णादीन्तनन्तरम् अनुस्वारो परतरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पुरुरूपम् अकारो मध्यम रूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धि सैषा गणेश विद्या गणकऋषि निःसृत गायत्री छंदा गणपति देवता ओम गणपते नमः एकदंता विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुषकध्वजम् कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानुमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वारतात् अवाधरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरोम् गणादीं पुरमुच्चार्य वर्णादीन्तनन्तरम् अनुस्वारो परतरा अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पुरुरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धि सैषा गणेश विद्या गणकऋषि निःसृत गायत्री छंदा गणपति देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुषकध्वजम् प्रकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं जायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशित शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानुमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वारतात् अवाधरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते
सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदं त्वयि लमेशति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवा त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यश्चन्द्रमास्तं ब्रह्मभूर्वस्वरो लिङ्गूर्यमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वारो परोत्तरा अर्धेन्दुलदितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारो पुरुरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सैषा गणेशविद्या गणकऋषि निश्रुतगायत्री छन्दा गणपति देवता ॐ गं गणपते नमः एकदन्ता विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् संभाषमं कुशधारणं रदं च वर्धमस्तेर्विभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुयुतं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां पुरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिन शिवसुताय श्रीवरदमूर्तये नमो नमः। सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं चिन्मया त्वमानन्दमयस्तं ब्रह्ममया त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरों गणादीं पुरमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वार परतरा अर्धेन्दुलदितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकारो पुरुरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सैषा गणेशविद्या गणकऋषि निश्रुतगायत्री छन्दा गणपति देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रदं च वर्धमस्तेर्विभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात्परम् नित्यं स योगी योगिनामरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि
त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय तं चिन्मया तमानन्दमय तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो गणादीं पुरमुच्चार्य वर्णादीन्तनन्तरम् अनुस्वारो परतरा अर्धेन्दुलिदितं तारेण रुद्धम् एतत्तवमनुस्वरूपं ककारो पुररूपम् अकारो मध्यं रूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सहिषा गणेशेद्या गणकऋषि निश्रुतगायत्री छन्दा गणपति देवता ओम गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारणं रथं च वर्धमस्ते बिभ्राणं मुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृति पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय तं चिन्मया तमानन्दमय तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरो चार्यवर्णादीन्तनन्तरम् अनुस्वारोपरवत्रा अर्धेन्दुलिदितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारो पुररूपम् अकारो मध्यरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सहिषा गणेशविद्या गणकऋषि निश्रुतगायत्री छन्दा गणपति देवता ओम गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमङ्कुशधारणं रथं च वर्धमस्ते बिभ्राणं मुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकंपिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां पुरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोद्वार्तात् अवाधरात्तात सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरों गणादीं पुरमुच्चार्य वर्णादीन्तरन्तरम् अनुस्वारः परतरा अर्धेन्दुलितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषि निःसृतगायत्री छन्दः गणपति देवता ओम गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् चादौ प्रकृति पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां पुरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिष्यम् अवपश्चात्तात अवपुरस्तात् अवोत्तराणि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयात्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरों गणादीं पुरमुच्चार्य वर्णादीन्तरन्तरम् अनुस्वारः परतरा अर्धेन्दुलितं तारेण रुद्धम् एतत्तवमनुस्वरूपं ककारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धि सैषा गणेशविद्या गणकऋषि निःसृतगायत्री छन्दः गणपति देवता ओम गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकंपिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्तरम् तुम स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि तम साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वारतात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रतीति भूमिरापो नलो निलो नवा त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरौ गणादीं पुरमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वार परतरा अर्धेन्दुलितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सहिषा गणेशविद्या गणकऋषि निःसृत गायत्री छन्दा गणपति देवता ओम गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुरस्तं पाशमं कुशधारणं रदं च वर्धमस्तेर्बिभ्राणं मुषगध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचा नमोशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वारतात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवा त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरौ गणादिपुरमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वार परतरा
अर्धेन्दुलितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धि सहिषा गणेश विद्या गणकऋषि निश्रुत गायत्री चंदा गणपति देवता ओम गं गणपति नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् नित्यं स योगी योगिनामरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तम साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानोजिषम् अवपश्चात्तात् अपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मय तं चिन्मया तमानन्दमय तं ब्रह्ममय तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेचति सर्वं जगदिदं त्वयि प्रतीति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मपूर्वस्वरो गणादीं पूर्वमुच्चार्य वर्णादीन् अनन्तरम् अनुस्वारो परोत्रा अर्धेन्दुलितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धि सहिषा गणेश विद्या गणकऋषि निश्रुत गायत्री चंदा गणपति देवता ओम गं गणपते नमः एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्रं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणमुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनामरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिन शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानमशिषम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पायि पायि समन्तात् तं वाङ्मय तं चिन्मया तमानन्दमय तं ब्रह्ममय तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि
सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेचति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीता त्वं देहत्रयातीता त्वं कालत्रयातीता त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादीं पुरमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरा अर्धेन्दुलितं तारेण रुद्धम् एतत्तवमनुस्वरूपं ककारो पुररूपं ककारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धि सहिषा गणेशविद्या गणकऋषि निश्रुत गायत्री छन्दा गणपति देवता ओं गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारणं रदं च वर्धमस्ते बिभ्राणं मुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यो योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिनि शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानमोशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय तं जिन्मया तमानन्दमय तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गुरुमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरा अर्धेन्दुलितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धि सहिषा गणेशविद्या गणकऋषि निश्रुत गायत्री छन्दा गणपति देवता ओं गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारणं रदं च वर्धमस्ते बिभ्राणं मुचकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्रा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिनि शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि
तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्व माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमोशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय तं चिन्मया तमानन्दमय त्वं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवा त्वं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरों गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरा अर्धेन विलसितं तारेण रुद्धम् एतत्तवं स्वरूपं ककारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धिः सहिषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दा गणपति देवता ॐ गणगणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारणं रथं च वर्धमस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरा एकदन्ताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्तये नमो नमः हरि ओं नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं दर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानोशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवचोद्वार्तात् अवादरात्तात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय तं जिन्मया तमानन्दमय तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्वस्वरों चार्यवर्णादीन् तदनन्तरम् अनुस्वार परतरा अर्धेन विलसितं तारेण रुद्धम् एतत्तवं स्वरूपं गकारो पुररूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहिता सन्धिः सहिषा गणेशविद्या गणकऋषिः निःसृतगायत्री छन्दा गणपति देवता ॐ गणगणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारणं रथं च वर्धमस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं
कुन्दानुलिप्ताङ्गं रक्तपुष्पैः सुविजितं भक्तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्ना गणपतये नमः प्रमथपतये नमस्ते सुलंबोदराय एकदंताय विघ्ननाशिनी सुसुताय श्रीवरदमूर्ते नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं दर्तासि तमेव केवलं हर्तासि तमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानमोशिषम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोद्वार्तात अवादरात्तात सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वसीष्टति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मपूर्वस्वरो गणादीं पूर्वमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वारपरतरः अर्धेन्दुलितं तारेण रुद्धम् एतत्तवनुस्वरूपं गकारो पुररूपम् अकारो मध्यरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं सहितासन्धिः सहिषा गणेशविद्या गणकऋषिः निश्रुतगायत्री छन्दः गणपति देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमं कुशधारणं रथं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकप्रवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुजितं तानुकम्पिनं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतिः पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्ना नमो व्रातपतये नमो गणपतये प्रमथपतये नमस्ते सुलंबोदराय एकदन्ताय विघ्ननाशिने सुसुताय श्रीवरदमूर्तये नमो नमः हरि ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं दर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवदातारम् अवानुचानमोशिषम् अवपश्चात्तात अवपुरस्तात् अवोत्तरात्तात अवदक्षिणात्तात अवचोद्वार्तात अवादरात्तात सर्वतो मां पायि पायि समन्तात् तं वाङ्मयस्तं जिन्मया तमानन्दमयस्तं ब्रह्ममया तं सच्चिदानन्दादित्योऽसि तं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वसीष्टति सर्वं जगदिदं त्वयि लमेशति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाक्पदानि तं गुणत्रयातीता तं देहत्रयातीता तं कालत्रयातीता तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मपूर्वस्वरो गणादीं पूर्वमुच्चार्य वर्णादीन्दनन्तरम् अनुस्वारपरतरः अर्धे
ऐन्दुलितं तारेण रुद्धं एतत्तवमनुस्वरूपं गकारो पुररूपम् अकारो मध्यरूपम् अनुस्वारश्चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्धिः सहिषा गणेशविद्या गणकर्षे नित्युद्गायत्री छन्दा गणपति देवता ॐ गं गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशमुकुशधारणं रदं च वर्धमस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं चन्दाङ्गलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देव जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परं ध्यायति यो नित्यं स योगी योगिनाम्रः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदतर्शीर्षं युयते स ब्रह्मव्याय कल्पते स सर्वथा सुखमेधते स सर्वविघ्नेन बाध्यते स पञ्चमहापापात् प्रमुच्यते स सद्विजानो दिवसकृतं पापं नाशयति प्रातर्दियानो रात्रिकृतं पापं नाशयति सायं प्रातः परिविजानो अपापो भवति सर्वत्र धियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षं शिष्टायन्दन् यो यदि मोदासति स पापीयान् भवति तत्र वर्तनात् यं यं काममदीते तं तं दमनेन साधेत अनेन गणपतिन विशंसति सवाग्नि भवति चतुर्थ्यान् मनसं जपति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्या वर्णं विद्यात् न बिभेति कदाचनेति यो दुर्वां कुरेर्यति स वै श्रवणोपो भवति यो लाजर्यति स यशोवान् भवति स मेघावान् भवति यो मोदकसहस्रेण यति स वाञ्छितं फलं वाप्नोति यसाध्यसमिद्वरति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणां सम्यग्रायित्वा सूर्यवर्चस्वी भवति सूर्यग्रे मानद्या प्रतिमासनि दौवा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद हितोपनिषत् ॐ स नावतु स नो भुनक्तु स वीर्यं कर्वावहै तेजस्विनावधि तमस्तु मां विद्विषावहै ॐ शान्ति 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 कर्णैः शृणुयां देवा भद्रं पश्येमाक्षवीर्यजत्रा स्थिरैरङ्गे सुष्ठुवांसस्तनु नुर्विवेक्षेम देवतमिदायु ॐ स्वस्ति निन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्टनेमि स्वस्ति नो बृहस्पति ददातु ॐ शान्ति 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 प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं सरे नित्यं आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशे तु गजानन द्वादशैतान् नामानि त्रिसन्ध्या पठेन्द्रा न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विमासे फलं लभते संवत्सरेण सिद्धिं च लभते नात्र संशया अष्टभ्यो ब्राह्मणभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकटिनाशनं श्री गणपति स्तोत्र संपूर्णं गणपति बाप्पा गणपति बाप्पा मंगलमूर्ति